पूर्वं द्वितीयस्तरं न पठितवान् सम्यक् प्रकारेण, तृतीयस्तरविषये चिन्तयति भवान्। पूर्वं सम्यक् ज्ञानं भवेत्। शनैः शनैः वयं तृतीयस्तरं गमिष्यामः। संस्थानीयाः जानन्ति यत् एते द्वितीयस्तरमपि सम्यक् प्रकारेण न पठितवन्तः, न समाप्तिर्जाता। अत एव अत्र हाँ, तर्हि सर्वप्रथमं वयम् अद्य पठिष्यामः वर्णमाला विषये। वर्णानां समूहः इति वर्णमाला। अत्र पदद्वयमस्ति, वर्णः तथा च माला। वर्णः इत्युक्ते कः वर्णविषये वयं ज्ञास्यामः अग्रे। वर्णः भवति तत्र कस्यापि भाषायाः इकाई या भवति, मूलवर्णः वर्णः। मूलवर्णः इति न, मूलं कस्यापि भाषायाः मूलं भवति वर्णः। तत्र माला इत्युक्ते समूहः, आवलिः, पङ्क्तिः। तर्हि वर्णानां या माला भवति, आवलिः भवति, पङ्क्तिः भवति, सा भवति वर्णमाला। तर्हि अस्माकं मनसि आगच्छति किं वर्णमाला विषये वयं ज्ञातवन्तः, तस्य भेदः कः भवति? तदर्थम् आगच्छति वर्णस्य द्वौ भेदौ भवतः। तर्हि प्रश्नः आगमिष्यति, वर्णस्य कति भेदाः सन्ति? प्रश्नः सर्वदा यदा संख्यावाचकः प्रश्नः भवति सर्वदा बहुवचने एव भवति, किन्तु उत्तरम् एकवचने, द्विवचने, बहुवचने च यथा तत्र अस्ति तथा वयं दातुं शक्नुमः। तर्हि वर्णमालायाः कति भेदाः सन्ति? वर्णमालायाः बहुभेदौ स्तः। अथवा सरलरूपेण भेदद्वयं भवति। वर्णमालायाः भेदद्वयं भवति। अथवा इदानीं प्रथमः भेदः अस्ति स्वरः, द्वितीयः भेदः भवति व्यञ्जनानि। इत्युक्ते व्यञ्जनम्, एकवचने व्यञ्जनं, स्वरः व्यञ्जनं, बहुवचने स्वराः व्यञ्जनानि। यतोहि एकः स्वरः न भवति, एकं व्यञ्जनं न भवति, अत एव अत्र बहुवचने लिखितमस्ति। अनन्तरम् अस्यापि प्रश्नः आगच्छति, अत्रापि कस्यापि नागच्छति चेत् आगच्छेत्। इत्युक्ते स्वरः कः, स्वराः के? तदा अत्र लिखितं भवति स्वयं राजन्ते इति स्वराः। स्वयं राजन्ते इत्युक्ते यस्य स्वयं राजनं भवति, शासनं भवति, यः स्वयमेव शासनं करोति, यस्य नाम उच्चारणे कस्यापि अन्यस्य वर्णस्य सहायता न स्वीकरणीया भवति। स्वराः स्वतन्त्राः, फ्रीडम, पूर्णरूपेण। यथा अत्र अस्माकं स्वतन्त्रता दिवसः आगच्छति खलु, 26 जनवरी अस्ति। आम् महोदय। पंचदश अगस्त मासस्य 15तमः दिनाङ्कः अस्ति अस्माकं स्वतन्त्रता दिवसः। तस्मिन् दिवसे वयं किमपि आचरिष्यामः। यदि कस्यचित् विद्यालये गन्तव्यः नास्ति, यदि अधिकाधिका संख्या भविष्यति तर्हि अत्रैव वयं संस्कृतेन स्वतन्त्रता दिवसस्य आचरणं करिष्यामः। यथा भविष्यति तथा चिन्तयिष्यामः। इतोपि रक्षाबन्धन पर्व अपि आगच्छति। ततः रक्षाबन्धन पर्वणः दिवसे संस्कृतदिवसस्य आचरणं भवति। ततः 3 दिवसपूर्वं, ततः 3 दिवसपरं, नाम एकसप्ताहं यावत् संस्कृतसप्ताहः इति आचर्यते। वयमपि संस्कृतसप्ताहम् आचरिष्यामः। संस्कृतसप्ताहे सुभाषितं, गीतं, श्लोकं, भाषणं वयम् अत्र करिष्यामः। अतः अन्येषां तत्र सत्राणाम् अपेक्षया अगस्त मासस्य या इयं कक्षा अस्ति, अत्र भवताम् अधिकः तत्र भवतां पार्श्वे कालः भविष्यति, भवन्तः अधिकरूपेण वदिष्यन्ति। इदानीम् अत्र दिनद्वये किञ्चित् पठामः, अनन्तरं वयमपि वदिष्यामः, भवन्तः अपि वदिष्यन्ति। स्वराः स्वयं राजन्ते इति स्वराः, येषाम् उच्चारणं स्वयमेव भवति, स्वतन्त्राः भवन्ति। अनावश्यक ध्वनिः आगच्छति चेत् म्यूट् कुर्वन्तु। यदा भवतां स्वरः भवति तदा अन्म्यूट्। तर्हि ये स्वतन्त्राः ते स्वराः,
किन्तु व्यञ्जनानां किं भवति स्वराणां सहायतया उच्चारणं भवति अतएव व्यञ्जन्ते एभिः इति व्यञ्जनानि नाम येषां विभागः भवति येषां तत्र उच्चारणे स्वराः भवन्ति स्वराणां सहायतया येषां वर्णानाम् उच्चारणं भवति तानि भवन्ति व्यञ्जनानि कथमिति वयम् अग्रे द्रक्ष्यामः कथम् उच्चारणं भवति सर्वप्रथमं लौकिकसंस्कृतसाहित्यदिशा नाम लौकिकसंस्कृतसाहित्ये कति वर्णाः भवन्ति एतस्मिन् यदा वयं चिन्तनं करिष्यामः तदा तत्र उत्तरम् आगच्छति त्रयोदशस्वराः अहं लौकिकसंस्कृतसाहित्यं किमर्थम् उक्तवान् यतोहि अत्र लौकिकं संस्कृतसाहित्यं भवति वैदिकं भवति पाणिनीय अष्टाध्याय्याः अनुसारमपि भवति पाणिनीयशिक्षानुसारं भवति ऋक्प्रातिशाख्यानुसारं भिन्नं भवति नाम भिन्नभिन्नग्रन्थाः भिन्नभिन्नवर्णानां तत्र ते अङ्गीकारं कुर्वन्ति यत् भिन्नभिन्नवर्णाः भवन्ति किन्तु लौकिकसंस्कृतसाहित्ये इत्युक्ते सामान्य यत् इदानीं साहित्यं वयं पठामः संस्कृतं पठामः तदेव अस्ति लौकिकं साहित्यं लौकिकसंस्कृतसाहित्ये त्रयोदशस्वराः भवन्ति ते के इति पश्यामः अ आ इ ई उ ऊ रि री लृ ए उ ऐ औ अत्र हिन्द्यानुगुणं लिखितमस्ति ए ऐ उ औ एवं न पठामः न तु वदामः न स्मरामः ए ओ ऐ औ इति अस्य वार्ता वयं तत्र द्रक्ष्यामः अग्रे कथम् अस्य यतोहि अनेन पठिष्यामः चेत् सन्धि समास इत्यादिकं यत्र कुत्रापि सहायता भवति प्रत्याहारवर्णानां सर्वत्रापि असम्यक् करिष्यामः तदर्थम् ए उ ऐ औ स्वराः अभवन् त्रयोदश तर्हि प्रश्नः आगच्छति परीक्षायां यदा कति स्वराः भवन्ति उत्तरं किम् त्रयोदश स्वराः भवन्ति त्रयोदश स्वराः भवन्ति अग्रे अस्ति पुनः यतोहि स्वरं पठितवन्तः त्रयोदशस्वराः व्यञ्जनानि पठितवन्तः त्रयस्त्रिंशत् न पठितवन्तः पठिष्यामः न तर्हि यथा अत्र मुख्यरूपेण लौकिकसंस्कृतसाहित्ये पश्यामः तदा तु अत्र स्वराणां भेदद्वयं भवति ह्रस्वस्वराः दीर्घस्वराः किन्तु एकः भेदः इतोपि भवति प्लुतस्वराः तस्मिन् विषये वयम् अग्रे पठिष्यामः तदपि पठिष्यामः किन्तु लौकिकसंस्कृतसाहित्ये यद् वयं इस समाज में न साधारण रूपे साधारण संस्कृत व्याकरणे तत्र द्वौ भेदौ एव भवतः व्यञ्जनानि त्रयस्त्रिंशत् कानि तस्मिन्नपि भेदद्वयं भवति वर्गीयानि अवर्गीयानि वर्गीयानि इत्युक्ते वर्गेषु विभागः भवति तादृशानि 25 वर्णानि भवन्ति अवर्गीयानि ये वर्गतः पृथक् भवन्ति तानि अवर्गीयानि तेषु अन्तस्थाः ऊष्माणः क्षलमूष्माणः यणोऽन्तस्थाः इत्यनेन सूत्रेण एतेषां तत्र विवरणं भवति तर्हि 25 वर्गीयानि अवर्गीयेषु अन्तस्थाः 4 ऊष्माणः 4 4 4 8 तर्हि अवर्गीयानि व्यञ्जनानि 8 भवन्ति वर्गीयानि 25 तर्हि 25 8 कति अभवन् 33 व्यञ्जनानि अभवन् सम्यक् इदानीं ह्रस्वदीर्घस्वरेषु वयं भेदं पश्यामः तर्हि अत्र मूलरूपेण ह्रस्वस्वराः मूलह्रस्वस्वराः इति एकं भेदं वक्तुं शक्नुमः तर्हि अ इ उ इ लृ एते 5 ह्रस्वस्वराः भवन्ति अनन्तरं आ इ उ इ दृकारस्य दीर्घभेदः न भवति प्लुतभेदः केचन स्वीकुर्वन्ति केचन न स्वीकुर्वन्ति किन्तु ह्रस्वभेदः भवति एव अनन्तरम् ए उ ऐ औ तर्हि अत्र पश्यामः मूलदीर्घस्वराः तदा आ इ उ ऋ संयुक्तदीर्घस्वराः 4 ए उ ऐ
प्रश्नः आगच्छति संयुक्तदीर्घस्वराः कति भवन्ति अथवा सन्ध्यक्षराणि भाषाविज्ञानदिशा तत्र पृच्छन्ति सन्ध्यक्षराणि कति एवं प्रश्नः तत्र आगच्छति तदा वयम् एवं स्वीकुर्मः तर्हि एवं पञ्चह्रस्वस्वराः दीर्घस्वराः 8 तेषु मूलदीर्घस्वराः 4 संयुक्तदीर्घस्वराः अभवन् व्यञ्जनानि इदानीं वयं दृष्टवन्तः वर्गीयाणि व्यञ्जनानि कानि भवन्ति तत् पश्यामः वर्गीयाणि इत्युक्ते वर्गः भवति तत्र पञ्चवर्गाः भवन्ति पञ्चसु वर्गेषु तत्र पञ्चवर्णाः भवन्ति पञ्चगुणकं पञ्च पञ्चविंशतिः पचं 25 5 किं वदन्ति 5 5 ज 25 तर्हि अत्र 5 5 ज 25 इति अभवत् तर्हि पञ्चविंशतिः वर्गीयाणि अवर्गीयेषु तत्र अन्तस्थाः 4 उष्माणः 4 कवर्गे क ख ग घ ङ अत्र उच्चारयामः तदा अकारः आगच्छति चवर्गे च गौरव महोदय अथवा अन्ये म्यूट् कृत्वा भवन्तः शृण्वन्तु उच्चारयन्तु इदानीं मम कालः गौरव महोदय अहम् अन्म्यूट् करोमि भवान् म्यूट् करोति मम कश्चन नियमः तेषु एतत् अयं नियमः यः आसीत् न उक्तवान् वारं कश्चित् अन्म्यूट् करोति अहं म्यूट् करोमि भवन्तः अन्म्यूट् कुर्वन्ति मध्ये कक्षायां बाधाम् उत्पादयन्ति तदा साक्षात् ब्लाक् कृत्वा बहिः करिष्यामि ध्वनिः न आगच्छेत् सारा कश्चित् अस्ति तस्मादपि इदानीं समीचीनं म्यूट् कृतवान् यदा आवश्यकता नास्ति तदा ध्वनिं न उत्पादयन्तु भवन्तः शृण्वन्तु अन्यथा किं भवति भवतां श्रवणे अपि समस्या ममापि वदने समस्या अहमपि तत्र ध्यानपूर्वकं पाठयितुं न शक्नोमि तर्हि कवर्गे क ख ग घ ङ चवर्गे च छ ज झ ञ तारा महोदय म्यूट् करोतु किमर्थं वारं अन्म्यूट् करोति कृपया दूरवाणीं तदर्थं किञ्चित् दूरे स्थापयन्तु वीडियो उद्घाटयन्तु वा न उद्घाटयन्तु आराम से रख के सम्यक् प्रकारेण तत्र संस्थाप्य पठन्तु चवर्गे च छ ज झ ञ टवर्गे पश्यामः ट ठ ड ढ ण टवर्गः ततः परम् आगच्छति तवर्गः त थ द ध न बहवः किं कुर्वन्ति का हा गा तत्र आकारं योजयन्ति एवं नास्ति काका कृष्णः सः विषयः भिन्नः का तत्र आकारान्तं न योजयन्तु को न त थ द ध न प फ ब भ म इसमें भी न तस्मिन्नपि अकारः अस्ति तदर्थमेव भवन्तः वदन्ति अकारः न भविष्यति चेत् उच्चारणं कर्तुं न शक्ष्यन्ति स्वरः स्वरेषु तत्र ह्रस्वाकारः अस्ति उच्चारणार्थम् अन्तस्थाः 4 य व र ल तस्मिन्नपि य व इति अर्धस्वरः इति एतेषां संज्ञा उच्यते उष्माणः 4 श श स ह तदर्थं किमर्थम् उच्यते यतोहि एतेषाम् उच्चारणे उष्मा बहिः आगच्छति यदा भवन्तः वदिष्यन्ति तदा अनुभवं कर्तुं शक्नुवन्ति हस्तमत्र स्थापयन्तु उष्मा गर्मी हीट् बहिः आगमिष्यति अयोगवाहः 4 अयोगवाहः 4 किमर्थम् एतेषां योगः नास्ति योगं न वहन्तु जैसे भारवाहकः वाहकः इति योजयामः चेत् करने वाला यथा यानचालकः तर्हि एकं तथैव भवति वाहकः अथवा वाहः यः योगं न वहति इति अयोगः यस्य योगः नास्ति योगं न वहति स एव अयोगवाहः तर्हि
न तो स्वरेषु एतेषां योगः अस्ति न तो व्यंजनेषु, दोनों से इनको अलग कर दिया गया। वर्णमालायां सन्ति एते, कहेंगे लेकिन भाई तुमको दूर रहना है, हाँ, अत्र नागच्छन्तु। तु तत्र एवमस्ति, अनुस्वारः विसर्गः जिह्वामूलीयः उपध्मानीयः। यथा भोजनं कुर्वन्ति सर्वेपि, भोजनेषु ये स्थालिकायां तत्र प्रभागः भेदः भवति, एकस्मिन् तत्र ओदनं भवति, कस्मिन् रोटिका भवति, अवलेहः, उपसेचनं, सूपः इत्यादिकं। जलमपि तस्मिन् न स्थापयन्ति न, कि एक खाना और बना दें उसमें पानी रख दें। जलस्य भिन्न क्रमः भवति, चषकः भिन्नः भवति न, गिलास अलग से रखते हैं। तथैव अत्र अपि अस्ति न, ये गिलास है समझिए न, अयोगवाः चत्वारः वर्णाः, अनुस्वारः विसर्गः जिह्वामूलीयः उपध्मानीयः। तर्हि प्रश्नः भवति, एते के अनुस्वाराः कः, विसर्गः कः, जिह्वामूलीयः कः, उपध्मानीयः कः? तर्हि अनुस्वारः इत्युक्ते वर्णस्य उपरि यत् बिन्दु इति दृश्यते, बिन्दुवत् न, कंचन टन तम पम इत्यादिकम्। अथवा व्याकरणानुसारम् अत्र वयं पश्यामः तदा तत्र पञ्चमाक्षरवर्णाः आगच्छन्ति। यदा पञ्चसु वर्गीयव्यञ्जनानि ततः परं भवन्ति, तस्य यः अनुस्वारः तस्य अनुस्वारस्य स्थाने यः ततः परं यः वर्णः, तस्य पञ्चमः वर्णः तत्र भविष्यति। यथा उदाहरणरूपेण अहम् एकम् उदाहरणम् अत्र स्थापितवान् अस्मि, पङ्कजः। तो ककारतः पूर्वम् अनुस्वारः अस्ति, तदर्थं ककारस्य पञ्चमः वर्णः कः, ङा। अतः ङा आगतं, हलन्तयुक्तम् आगमिष्यति, अनन्तरं तस्मिन् का इति, तर्हि पङ्कजः। अथवा घण्टानादं भवति न, घण्टा इति भवति, तर्हि घण्टा, घकारस्य उपरि अनुस्वारः अस्ति किन्तु टकारः अस्ति, अतः णकारः भविष्यति, अर्धणकारः घण्टा एवं शुद्धं तत्र भवति न। चञ्चलः, तर्हि चकारः, चकारस्य उपरि अनुस्वारः तथा परं यः चकारः अस्ति तस्य ञकारः भवति, ञ, तर्हि चञ्चलः एवं तत्र भविष्यति। एवमेव अत्र पञ्चमाक्षरवर्णानां प्रयोगं कर्तुं शक्नुमः। अनन्तरं भवति विसर्गः। अत्र ध्यानम् एवं दातव्यं यत् चन्द्रबिन्दुः न भविष्यति, केवलं बिन्दुः भविष्यति, तदैव अनुस्वारः। अन्यथा तस्य ज्ञानं भविष्यति, अनुनासिके तस्य वर्णनं भविष्यति। ञमङणना नाम नासिका च। हाँ, मधुबाला महोदय किमपि प्रष्टुमिच्छति किम्? अस्तु, विसर्गः नाम यदा कदा भवति, अहं प्रथमं वारं गतवान् यदा गूगल मीट द्वारा 2021 वर्षे 2021 मध्ये, कोरोनातः पूर्वमेव आसीत् अथवा आसीत् एवमेव, तो एकः तिरुपति मध्ये महोदयः पाठयति, उदयनाचार्यः, न्यायशास्त्रं पाठयन् आसीत्। लिंक प्राप्तम्, अहं न जानामि स्म, लिंक माध्यमेन किमपि न करणीयम्, उक्तवान् तत्र उद्घाट्य आगच्छन्तु। उद्घाट्य आगतवान्, प्रातः कालस्य किम् किं महोदय? तस्याः दूरवाण्यां ध्वनिः न आयाति। अस्तु, तर्हि भवत्याः अन्तर्जालीया समस्या स्यात्, अन्ये शृण्वन्ति न? आं महोदय। आं महोदय। हाँ, तर्हि अहं प्रथमं वारं यदा गतवान् तु तत्र साक्षात् उद्घाट्य गतवान्। प्रातः कालस्य समयः आसीत्, कदाचित् 6:00 हाँ 6:00 6:00 शयनं भवति स्म तदानीन्तनकाले। साक्षात् 6:30 7:00 उत्तिष्ठामि स्म। उत्थितवान्, दन्तधावनं कुर्वन् आसम्, मम वीडियो अपि आन् आसीत्, आडियो अपि आन् आसीत्। तदा सर्वे पश्यन्ति यस्य ऑडियो आगच्छति। तदा या भगिनी प्रेषितवती आसीत्, सा उक्तवती, भ्राता तत्र वीडियो भवतः आन् अस्ति। तो अहं साक्षात् कैमरा तः उपरि एवं हस्तं कृतवान्,
सीधे कैमरा के ऊपर हाथ लगा दिया। आप बताइए करना कहाँ है? तद वदतु। कहाँ से बंद करेंगे? तदा सा बोधितवती अधः तत्र अस्ति वीडियो का विकल्प, उस पे और ऑडियो दोनों बंद करिए। तो कथनस्य अस्या यदि ज्ञानं यदा कदा अज्ञानतावशादपि भवति तदर्थं वदामि, किंतु बोधनमपि आवश्यकम। यदा कदा हमको वीडियो खोल दिया, हमको पता ही नहीं है या गलती से टच हो गया ना, तो तदा भवति, अतः दूरवाणी किंचित दूरे भवति न, तदा किं भवति, एवं समस्याः न आगमिष्यन्ति। हाँ, तु अत्र विसर्गः, विसर्गः कः? यत्र यथा तदर्थम् अनुस्वारः इत्युक्ते बिन्दुः चन्द्रबिन्दुः न भवेत्। चन्द्रबिन्दुः इत्युक्ते तत्र भिन्नः तस्य भविष्यति। विसर्गः, विसर्गः कः, खः, सः, अत्र पश्यामः चेत् विसर्गः, विसर्गमध्ये एव विसर्गः अस्ति। अनुस्वारः जिह्वामूल्यः उपद्मानीयः, रामः, कृष्णः, सोहनः, मोहनः, अत्र अकारान्त इकारान्त उकारान्त पुल्लिङ्गेषु तु प्रायः विसर्गः भवति एव। तु एवम् अस्य चिह्नम् अस्ति। अनन्तरम् अस्ति जिह्वामूल्यः उपद्मानीयः। लौकिकसाहित्ये किमस्ति? द्वयोः प्रयोगः न भवति, अनुस्वारस्य विसर्गस्य च प्रयोगः अधिकः भवति। जिह्वामूल्यः कः? जिह्वामूल्यः इत्युक्ते ककाभ्यां पूर्वं यदा विसर्गः भवति तर्हि ततः पूर्वं तस्य विसर्गस्य स्थाने अर्धविसर्गवत् उच्चारणं करणीयम्। आधे विसर्ग की तरीके से उच्चारण करना है, न पूर्णं न करणीयम्। कथमिति? तदा यदा वयम् अस्माकं चिन्तनं कथं, यः वर्णः अस्ति ततः परं तस्य एव वर्णस्य उच्चारणं कुर्वन्तु। मूलवर्णस्य आकार नहीं जोड़िए, उसी वर्ण का आप उच्चारण कर दीजिए। जैसे रामः करोति, हिन्द्यामपि वदामि केचन नवीनाः येन अवगमनं स्यात्। जिह्वामूलीय वर्ण वो होते हैं जब का और खा के पहले विसर्ग होता है, तो जो का और खा के पहले विसर्ग है उस विसर्ग को अर्ध विसर्गवत उच्चारण करते हैं। उसके लिए हमें क्या करना है? यदि का है तो का एक वर्ण और जोड़ देंगे, विसर्ग को हटा देंगे। अपने आप मूल व्यंजन रहेगा तो विसर्ग में होता ही है। इसमें क्या है, आकार जोड़ करके जोड़े हैं, मूल व्यंजन में आकार नहीं होता है। हाँ, केवलम उच्चारणार्थम तेषां तत्र प्रयोगः भवति। खा है तो खा के पहले आधा खा जोड़ देंगे। यथा रामः करोति तर्हि भविष्यति रामक करोति, शुद्धम उच्चारणम रामक करोति, एक का और जोड़ देंगे। ठीक। कृष्णः खादति तदा कृष्णक खादति, कृष्णक खादति। ज्ञातवन्तः सर्वेपि? आम् महोदय। अनन्तरं तथैव तथैव अस्ति उपध्मानीयः। बहवः कश्चन एकः पाठितवान् आसीत्, का के स्थान पे भी का करना है, खा के स्थान पे भी का ही करना है। तथा न, यदि अत्र खकारः अस्ति तर्हि खकारस्य कुर्मः खलु, ककारस्य किमर्थम्? तर्हि यः वर्णः तस्यैव वर्णस्य तत् करणीयं, यतोहि तस्यैव तु अर्धविसर्गवत् उच्चारणं करणीयं। तथैव अत्र उपध्मानीयः, तर्हि पकारात् अथवा फकारात् पूर्वं वही समान नियम यहाँ भी है। पकार के पहले विसर्ग हो अथवा फकार के पहले विसर्ग हो, तो इन विसर्गों के स्थान पर उसी व्यंजन को हम लगा देंगे अथवा अर्धव्यंजनम स्थापयामः। तदा रामः पठति, राम पठति, राम पठति, एकं पकारम् इतोपि योजयामः। तत्र एकं समस्तपदं भविष्यति। उच्चारणे अपि बहु सम्यक् उच्चारणं करिष्यन्ति चेत् आनन्दः आगमिष्यति। यदा सम्यक् उच्चारणं करिष्यन्ति न, अथवा यदि कश्चित् करोति श्रुत्वा आनन्दः आगच्छति। वदन्ति काका कृष्णा पिका कृष्णा, काका स्थाने काकः स्थाने काका वदन्ति, काका कृष्णा किसना इति वदन्ति, किसना पिका किसना को भेद पिक काकयो, तत्र विसर्गस्य स्थानमेव नास्ति, न सम्यक् भाति। तथैव काक कृष्ण पिक कृष्णः को भेद पिक काकयोः, वसंत समये प्राप्ते काक काक पिकः पिकः। अत्र किमस्ति? प्रायः
जिह्वामूल्यस्य उपध्मानीयस्य च द्वयोः अपि प्रयोगः अस्ति। तर्हि अत्र रामः पठति, रामः पठति, कृष्णः फलं खादति, अत्रापि फकारात् पूर्वं विसर्गः, अतः कृष्णफलं, कृष्णफलं खादति। अत्र अन्यत्र समस्या नास्ति, केवलं ककार अथवा फकार के पहले विसर्ग हो तदा जिह्वामूलीयः, पकार अथवा फकार के पहले हो तो पद्मानीयः। नाम अलग अलग है, काम एक है, न? कार्यम एकमेव, केवलं नाम भिन्नमस्ति। हाँ, यदि कश्चित् शिक्षकः पाठयति, साहित्यस्य शिक्षकः, कार्यं साहित्याचार्यः एव, साहित्यमेव पाठयति, किन्तु नाम अलग अलग अस्ति, भिन्न भिन्नं नाम अस्ति। इदानीं संयुक्तवर्णविषये वयं पठिष्यामः। संयुक्तवर्णाः के? संयुक्तवर्णानां किमर्थम् अत्र का उपयोगिता? यदा वयम् उच्चारणं कुर्मः तदा किं भवति? सम्यक् उच्चारणं स्यात्, तदर्थं वर्णानां विभाजनस्य ज्ञानम् आवश्यकं। कः विभागः भवति, का मात्रा अस्ति? मात्रा बहवः किं कुर्वन्ति, यथा लिखितं भवति किरणः, बहवः किं कुर्वन्ति, पहले ई की मात्रा लगा देंगे, उसके बाद फिर का करेंगे, न? अथवा किसान इति अस्ति, कृषकः, हिन्द्यां किसान इति पश्यामः, तदा ई छोटी की मात्रा, फिर का, फिर सा, फिर बड़ा की मात्रा, फिर न, तत् असमीचीनमस्ति। तदर्थं यतोहि मूलवर्णः भवति, अनन्तरं तस्मिन् मात्रा योजिता भवति। स्वस्मिन्नपि यथा क्ष अस्ति, क्ष इत्यस्य यदा वयं विभाजनं कुर्मः, विभागं कुर्मः, तदा आगच्छति क तथा च ष। यदि कश्चित् ततः परम् अ इति मेलयित्वा भवति ष। योगी महोदयस्य यदि कश्चित् भाषणं श्रुतवान् तर्हि सः महोदयः बहु अस्य प्रयोगं करोति, शुद्धं प्रयोगं करोति, अथवा वैदिकाः ये सन्ति तेषामपि उच्चारणं समीचीनं भवति। अन्यथा उत्तरभारतीयेषु प्रायः पाठयन्ति स्थाने छ, कक्षा स्थाने कक्षा इति वदन्ति, कक्षा इति तु अन्तः वस्त्रं भविष्यति, न? अतः तन्न स्यात्, तदर्थं कक्षा इति वक्तव्यम्। एतस्मिन्नेव सन्दर्भे प्रायः यदा यदा अहं पाठयामि, एकस्य मित्रस्य उदाहरणं मम सम्मुखे आगच्छति पुरतः। सः एकस्यां कक्षायां पाठयन् आसीत्, B.Ed इत्यस्य प्रशिक्षणं चलति स्म देहल्याम्। उक्तवान् हिन्दीं पाठयन् आसीत्, किमपि शब्दम् उक्तवान्, तदा तस्मिन् आगतं कक्षा, सर्वे बालकं हसनम् आरब्धवन्तः। तदा मानिटर् भवति, नायकः, कक्षानायकः तम् उत्थापितवान्, किमर्थं हसन्ति एते, किम् अभवत्? तदा कक्षानायिका आसीत्, सा उक्तवती, महोदय कक्षा न भवति, कक्षा भवति, कक्षात्र अन्तःवस्त्रस्य कृते उच्यते। सः ज्ञातवान् कथनस्य अस्य अस्माकं हासः न स्यात्, कश्चित् अस्माकम् उपरि न हसेत्, तदर्थं ज्ञानम् आवश्यकम्। वैदिकेषु किं भवति? यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन्न, एवं ते किं पठन्ति? यज्ञेन, यज्ञः, तर्हि ज्ञ इति पठन्ति। तर्हि जकारः, ञकारः तथा च अकारः, ज्ञ। त्र सर्वत्र समस्या नास्ति, त्र अत्र तु ज्ञानं सम्यक् एव। त योगः र योगः अ। द्य यथा विद्यालयः, बहवः किं लिखन्ति? विद्यालयः वदन्ति, विद्यालयः लिखन्ति अपि, लेखनेषु अपि दोषः भवति। ओं त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्षीयमामृतात्, अत्र कुत्रापि अस्ति द्य अस्ति। अस्ति अथवा अन्यत्
कश्चिदासीत् अन्यः कश्चित् श्लोकः एकः कुम्भमेलायां तत्र विक्रीणन् आसीत्, बेच रहे थे एवं श्लोकं लिखित्वा, तत् असम्यक आसीत्। तदा अहं बोधितवान्, वो समझे नहीं पाए कि ये आधा दा और धा का सही है कि द्या सही, कहे बस थोड़ा सा प्रिंटिंग त्रुटि है, उसमें नीचे से पाई कर दिए हैं, फॉन्ट परिवर्तित हो गया है, ये उसमें मिला के कर दिए हैं। यदा वयम एव न ज्ञास्यामः बहवः वदन्ति महोदय मंत्रम पठामि, बहुत काल से मंत्र जप रहे हैं, लाभः नास्ति। मंत्रस्य लाभः तदैव भविष्यति यदा भवन्तः सम्यक् मंत्रं जपिष्यन्ति, मंत्रस्य उच्चारणं सम्यक् करिष्यन्ति। बुखार के स्थान में खा लीजिए ठंडी की दवा, शीतस्य औषधिं स्वीकुर्वन्ति, अनन्तरं वदन्ति महोदय ज्वरः मम सम्यक् एव नाभवत्। कासस्य स्वीकुर्वन्ति, कासः गच्छति तदा ज्वरस्य औषधिं स्वीकुर्वन्ति, ज्वरः अस्ति तदा कासस्य, तथैव अस्ति। उच्चारणं सम्यक् करिष्यन्ति तदा एव तस्य लाभः। तर्हि द्या इति इत्यस्य अभवत् द योगः यकारः योगः अ, ध दकारः योगः ध योगः अकारः। अत्र भवतां कृते एतदर्थं न वदामि, अधिकः समयः न स्यात्, अहमेव तदर्थं बोधयामि। तर्हि ब्र अस्ति, ब योगः र योगः अकारः, ह्यः ह योगः य योगः विसर्गः, श्र यथा श्रमिकः, तर्हि श योगः र योगः अकारः, आ विद्महे इति पठामः न, तर्हि द योगः म योगः अ, अत्र विद्महे अत्र द म, अत्रापि बहु त्रुटिं कुर्वन्ति। अत्र किमस्ति, लेखन फॉन्ट पश्यन्तु, पहले दा लिखेंगे, दा के नीचे जो गोली लगा के नीचे करते हैं वो ना करके यहाँ नीचे जहाँ से मुड़ता है उसी में माँ जोड़ देंगे, तो दा आधा है और माँ पूरा है। यदा ध्यानेन द्रक्ष्यन्ति न तदा ज्ञानं भविष्यति, तथैव अत्र म स्थाने अपि अस्ति, हा पूरा नहीं करना है मुड़ करके, तत्र हकार मध्ये एव मा उसी में जोड़ देना है, इत्युक्ते हा आधा है फिर उसमें मा वर्ण पूरा है ना। ह्या इसी प्रकार से ह्या भी आपका है ना, अत्र पश्यन्तु, इत्युक्ते तर्हि बहवः किं वदन्ति ब्रह्मा, ब्रह्मा न भवति, पहले माँ आधा नहीं है, हा पूरा नहीं है, तत्र हा आधा है, माँ पूरा वर्ण है, तर्हि ब्रह्म ब्रह्मा, या ब्रह्मा ब्रह्मा नहीं, या ब्रह्माच्युत शंकर प्रभृतिभिर, ब्रह्मा ब्रह्मा नहीं। अब कहेंगे कि हम तो सही एकदम महोदय उच्चारण कर रहे थे, पढ़ रहे थे, कुछ लाभ ही नहीं हुआ। ब्रह्मा को ब्रह्मा पढ़ेंगे तो लाभ नहीं होगा न। असम्यक उच्चारणं करिष्यन्ति, अशुद्धम उच्चारणं करिष्यन्ति, तदा लाभः न भविष्यति। प्र इति अस्ति, प योगः र योगः अ इत्यादिकं संयुक्त वर्णाः अभवन्। वर्णविच्छेद विषये वयं श्वः पठिष्यामः। स्वातिकाण्डले महोदय अत्र कक्षा प्रायः भवती 9 समीपे एव आगच्छति, तर्हि कक्षा 9 समाप्तिर्कालः भवति, अतः भवती स्मरणं कृत्वा आगच्छतु यत् 8 कक्षा आरम्भः भवति, 9 समाप्तिः। हाँ महोदय। अहं चिन्तितवान् एवं तु नास्ति मम सूचनायां दोषः स्यात्, भवती प्रायः अहं पश्यामि इदानीमेव आगच्छति, कदाचित् समयं न प्राप्नोति अथवा विस्मरति, न जाने, किन्तु समयः कक्षायाः अस्ति 8 तः 9 पर्यन्तं। किञ्चित् भवन्तः न गच्छन्तु, सूचना द्वयमस्ति। प्रथमा सूचना तु एकम् अस्माकं या दादीजी अस्ति मीना महोदया, तस्याः ह्यः जन्मदिनाङ्कः आसीत्, दिवसः न, बर्थ, बहवः किं हैप्पी बर्थडे टू यू मनाएंगे, डेट और कहेंगे बर्थडे। डे तु प्रति सप्ताहम् आगच्छति, संडे मंडे टू ट्यूसडे वेडनेसडे, प्रायः अहं लिखामि, बोधयामि, तदर्थम् अहमपि पूर्वं यदा न मम मनसि आगतं, कश्चिदपि न उक्तवान् न, यदा भवन्तः एवमेव चिन्तनं करिष्यन्ति तदा ज्ञानं भविष्यति। अहं तदर्थं लिखामि जन्मदिनाङ्कस्य, जन्मदिनस्य न। इदानीमपि बहवः लिखन्ति संस्कृतज्ञाः, प्रायः लिखन्ति, बहवः किं प्रायः
द्वित्राः एव मादृशाः ये सन्ति चिन्तनं कृतवन्तः अथवा इदानीम् अहं बोधितवान् भवन्तः अपि करिष्यन्ति केचन तदा वरं न करिष्यन्ति चेत् मम कोऽपि दोषः नास्ति। अद्य